मो घना घनः शोभणशरेखणीनां संक्रन्दने निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमिखेन जुष्णाजुतकारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत्तत्सहध्वं युधो नर इकुहस्तेन वृष्णाः स इकुहस्तैः सनिसङ्गिभिर्वसि सगुं सृष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित सोममपाबाहु शरद्युग्रधन्वा प्रतिहिता वीरस्ता बृहस्पते परिदीया रक्षेण रक्षोहा मित्रान् अपबाधमानः प्रभञ्जनत्सेना भ्रमणो युधा जयन्नस्माकमेध्यवितारतानां बलविज्ञाय स्थवीर्यः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं वज्रबाहुं जयन्तमजमृणन्तमोजसा इमगुं सजात अनुवीरयध्वमिन्द्रगुं शकायो अनुशगुं रभद्वाम्मा अभिगोत्राणि सहसा दाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रदनाखाडयुध्योष्माकगुंशेन अवतु प्रयुष्यो इन्द्रयासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामिव जञ्जनीनां जयन्तीनां मरुतो यन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागं शर्ध उग्रं महानसा भुवनस्य वानाङ्घोको देवानां जयतामुदस्तात् उदर्खया मघवन्नायुधान्युषत्वानां मनागुंसि उद्वृतहन्वाजिनां वाजिनान्युद्रानां जयताज्यन्तु घोखाः श्माकमिन्द्रः श्मते सुध्वजे समाकञ्जा इकावस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताः वेगो अमीखा चित्तं प्रतिलोभयन्ति विहाराङ्गान् प्रेपरेहि अभिप्रेहि निर्दः सुतोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परापतसरभ्ये ब्रह्मगुंसिते गच्छा मित्रान् प्रपद्य स्वामामीकां कञ्चनोच्छिखा प्रेता जयता नर इन्द्रो वः शर्म यक्षतु उग्रावः सन्तु बाहवो नादृक्षाय जगततः असौ यासेना मरुतः परेखामभेति न ओजसा स्वर्धमाना ताङ्गोहत तमसा प्रवृत्ति न जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पदन्ति कुमाराभिः शिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यक्षतु विश्वाः शर्म यक्षतु मर्माणि ते वर्माणाच्छादयामि सोमस्त्वा राज मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरि।